श्रीमहालक्ष्मीस्तवः। नारायण उवाच देवी त्वां स्तोतुमिच्छामि न क्षमाः स्तोतुमीश्वराः। बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अन्तर्निर्वचनीयां च को वा निर्वुक्तमीश्वरः। स्वेच्छामयीं निराकारां भक्तानुग्रहविग्रहां स्तौमि वाक्मनसोः पारां किवाहं जगदम्बिके। परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यादिदेवीं च सर्वासामपि सम्पदां। योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वै वेदविदां जननीं वर्णयामि किं यया विना जगत्सर्वमबीजं निष्फलं ध्रुवं यथा स्तनन्दयानां च विना मात्रा सुखं भवेत्। प्रसीद जगतां माता रक्षास्मानतिकातरान् वयं त्वच्चरणाम्बोजे प्रपन्नाः शरणं गताः। नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः। ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः। हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः। सर्वज्ञायै सर्वदायै महालक्ष्मै नमो नमः। कुपुत्राः कुत्रचित् सन्ति न कुत्रापि कुमातरः कुत्र मात्रा पुत्रदोषं तं विहाय च गच्छति। स्तनन्दयेभ्य इव मेः मातर्देहि दर्शनं कृपां कुरु कृपा सिन्धो त्वमास्मन् भक्तवत्सले। इत्येवं कथितं वत्स पद्मायाश्च शुभावहं सुखदं मोक्षदं सारं शुभदं सम्पदः प्रदम्। इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन। इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिकण्ठे द्वाविंशोऽध्याये नारदा नारायण संवादे श्रीलक्ष्मीस्तवः।